ஆரம்பிக்கலாமா? ரெண்டு அணுவாக்கம் முடிச்சிட்டேன்ல, மூணு முடிச்சிட்டேனா? ரெண்டு முடிச்சிட்டேன், மூணு முடிச்சிட்டேன் இல்லையா? மூணு முடிச்சு, மூணு முடிச்சாச்சு. ஓகே, மூணாவது பிராக்டிஸ் பண்ணணும் குருஜி. பிராக்டிஸ் பண்ணலாம். ஒரு ஓம் गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीन्नाम वित्रयवतु। गणेशाय नमः। सरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। मणिसुंदर, மணிசுந்தர் சொல்றீங்களா? நான் சொல்றேன். நம சகமானாய மட்டும் சொல்லுங்க. नमः निव्याधिन आव्याधिनीनां पतये नमो नमः खगुवाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमदे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्सृगाविद्योजिगागुं सद्यो मुष्णतां पतये नमो नमोऽसि नक्तञ्चरभ्य प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविद्यश्च वो नमो नम आतन्वानेभ्य प्रदिददानेभ्यश्च वो नमो नम आयश्चद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्य शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। लक्ष्मी सभापति Lakshmi Sabapathy. I am here. Video on பண்ணிக்கிறீங்களா? என்ன ஆகலையே, சரி சொல்லுங்க சொல்லுங்க சொல்லுங்க. இதேவா? இதேதான். சாரி, நம சகமானாய. ஆமா சொல்லுங்க. நம சகமானாய நிவ்யாதின ஆவ்யாதினீனாம் பதயே நமோ நம ககுவாய நிஷங்கினே ஸ்தேனானாம் பதயே நமோ நமோ நிஷங்கின இஷுதிமதே தஸ்கராணாம் பதயே நமோ நமோ வஞ்சதே பரிவஞ்சதே சாயூனாம் பதயே நமோ நமோ நிச்சேரவே परिचरायारण्यानां पतये नमो नमः सृखाभ्यो शिखाविभ्यो जिखागुं सद्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नत्कञ्चरभ्य। प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः नमो नमः इषुमद्यो धन्वाविभ्यश्च वो नमो नमः आधन्वाणेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चद्यो विसृजद्यश्च वो नमो नमो स्यद्यो विद्यद्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्यो जाग्रद्यश्च वो नमो नमस्तिष्ठद्यो दावद्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। वेंकटरामन। हरि ओम्। नमः सहमानाय निव्याधिनीन आव्याधिनीनानां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिदागुं सद्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नत्कच्चरभ्य प्रकृन्तानां पतये नमो नमः उष्णिषीणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयज्जद्भ्यो विसृजद्भ्यश्च वो नमो नमो स्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभाभित्पतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः। Good. Okay. நிறைய பேர் I think recording அனுப்பிச்சிருக்கேன். நான் to listen to few. சிலது கேட்டிருக்கேன், சிலது கேட்கல. கேட்டுட்டு feedback. Okay, get started. So far so good. I mean, யாரெல்லாம் சொன்னாலோ நைஸ். I think overall அப்படிதான் இருக்கும்னு நான் எதிர்பார்க்கறேன். அப்படிதான் இருக்கும்னு நினைக்கிறேன். Should be there, should be like that. கேட்கறேன் இல்லையா? டெய்லி கேளுங்கோ, இல்ல மறந்து போயிடும். கேக்குறோம் குருஜி. ஆவி ஞாபகம் வச்சுக்கோங்க. ஆவி குக்கர்ல வேற ஆவி, வேற எந்த ஆவி இல்ல. குக்கர்ல வர ஆவி ஞாபகம் வச்சுக்கோங்க, அப்படி மறந்து போயிடும். சரியா? பிராக்டிஸ் பண்ணலன்னா சரி. Start with which alphabet today? Namagiri Ravindran. We'll start with N. Hari Om ji. சொல்றது அப்படியே ரிப்பீட் பண்ணுங்க. ஓகே ஓகே. நான் நமஹ நமோ சொல்ல போறது இல்ல. Just to familiarise the words. வேர்ட்ஸை மட்டும் தான் சொல்ல போறேன். ஆவ்யாதினீப்யோ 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 விவித்யந்தி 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 ப்யஸ் भ्यश्च यश्च यश्च विविद्यन्तेभ्यश्च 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 उगणाभ्य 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 उगणाभ्यस्त्रुगुम् उगणाभ्यस्त्रगुम् उगणाभ्यस्त्रगुम् हातीभ्यश्च சொல்லுங்க. அதி உகனபியஸ்டன்னு போட்டிருக்கேன். நான் இல்லைங்க. நான் போட்டுக்கோங்க. உகணா ஓகே, மாத்திக்கிறோம். हातीभ्यश्च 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 उगणाभ्यस्त्रुगुं हातीभ्यश्च उगणास्यत्रगुं हतीभ्यश्च उगणाभ्यस्त्रगुं हतीभ्यश्च गृत्सेभ्यो गृस्तेभ्यो गृस्तेभ्यो गृत्सपतिभ्यश्च गृस्तपदिभ्यश्च गृस्तपदिभ्यश्च प्रातेभ्यो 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 व्रातपतिभ्यश्च व्रातपदिभ्यश्च व्रातपदिभ्यश्च गणेभ्यो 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 गणपतिभ्यश्च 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 विरूपेभ्यो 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 विश्वरूपेभ्यश्च विश्वरूप्यभ्यश्च विश्वरूप्यभ्यश्च विश्वरूपेभ्यश्च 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 मोहन जयराम महद्भ्यः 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 क्षुल्लकेभ्यश्च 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 रतिभ्यो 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 रथेभ्यश्च रतेभ्यश्च रतेभ्यश्च रथेभ्यो रतेभ्यो रतेभ्यो रतपतिभ्यश्च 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 सेनाभ्यः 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 सेनानिभ्यश्च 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 शत्रुभ्यः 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 संग्रहीतृभ्यश्च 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 नमस्तक्षभ्यो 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 रतकारेभ्यश्च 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 कुलालेभ्यः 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 कर्मारेभ्यश्च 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 पुञ्जिष्टेभ्यो पुञ्जिष्टेभ्यो पुञ्जिष्ठेभ्यो निषाधेभ्यश्च निषातेभ्यश्च निषातेभ्यश्च इषुकृद्भ्यो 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 तन्वकृद्भ्यश्च तन्वकृभ्यश्च तन्वकृभ्यश्च मृगयुभ्यः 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 श्वणिभ्यश्च श्वनिभ्यश्च श्वनिभ्यश्च श्वभ्यः श्वभ्यः स्वभ्यः स्वभ्यः श्वपतिभ्यश्च स्वपदेभ्यश्च स्वपदेभ्यश्च। मालती नम आभ्याधिनीभ्यो नम आव्याधिनीभ्यो नम आव्याधिनीभ्यो। I called Malathi. ஒரு ஹாஃப் தான், இன்னொரு half. Next half I will call later. नम आभ्याधिनीभ्यो व्याधिनीभ्यो नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च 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 वो नमः वो नमः वो नमः। नम आभ्याधिनीभ्यो नम आव्याधिनीभ्यो नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः विविध्यन्तेभ्यश्च वो नमः विविध्यन्तेभ्यश्च वो नमः। नम आभ्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमः। नम उगणाभ्यस्तृगुम् नम उगणाभ्यस्तृगुम् नम उगणाभ्यस्तृगुम् हतिभ्यश्च वो नमः हतिभ्यश्च वो नमः हतिभ्यश्च वो नमः। नम उगणाभ्यस्तृगुम् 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 हतिभ्यश्च वो नमः। माधवन जी, माधवन जी। नमो गृत्सेभ्यो नमो गृत्सेभ्यो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च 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 नमो गृत्सेभ्यो गृत्सपतिभ्यश्च नमो गृत्सेभ्यो गृत्सपतिभ्यश्च नमो गृत्सेभ्यो गृत्सपतिभ्यश्च नमो भ्रातेभ्यो नमो भ्रातेभ्यो नमो भ्रातेभ्यो नमो भ्रातेभ्यो नमो भ्रातेभ्यो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च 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 नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो व्रातेभ्यो व्रातपतिभ्यश्च. ஜஸ்ட் அ ரிமைண்டர் எல்லாருக்கும், இந்த நமோ நமாவோட intonations have to be perfect. Okay, அப்பதான் வந்து சொல்லும் போது கரெக்டா வரும். ஒன்ஸ் ப்ராக்டிஸ் ஆயிடுதுன்னா அது தப்பா சொன்னேன்னா the further sentence will not, அது ஃப்ளூவெண்டா வராது. அதனால இந்த நமோ நம்ம இன்டர்நேஷன்ஸ் நான் எப்படி சொல்றேனோ அதே மாதிரி கேட்டு வாங்கி கரெக்டா சொல்லுங்க. ஓகே, மணிகண்டன் என் नमो गणेभ्यो नमो गणेभ्यो नमो गणेभ्यो गणपतिभ्यश्च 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 नमो गणेभ्यो नमो गणेभ्यो नमो गणेभ्यो गणपतिभ्यश्च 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 वो नमः वो नमः वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः नमो विरूपेभ्यो नमो विरूपेभ्यो नमो विरूपेभ्यो विश्वरूपेभ्यश्च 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 वो नमः वो नमः वो नमः नमो विरूपेभ्यो विश्वरूपेभ्यश्च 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 वो नमः। Kaja Mahesh. नमो महद्भ्यः। नमो महद्भ्यः। नमो महद्भ्यः। क्षुल्लकेभ्यश्च। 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 नमो महद्भ्यः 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 क्षुल्लकेभ्यश्च वो नमः। नमो महद्भ्यः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो रतिभ्यो। नमो रतिभ्यो। नमो रथिभ्यो। रथेभ्यश्च वो नमः। रथेभ्यश्च वो नमः। रथेभ्यश्च वो नमः। नमो रतिभ्यो रथेभ्यश्च वो नमः। नमो रतिभ्यो रथेभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमः। प्रेमा वेंकटेशन। नमो रथे। प्रेमा वेंकटेशन। नमो रथेभ्यो। नमो रथेभ्यो। नमो रथेभ्यो। नमो रथेभ्यो। नमो रथेभ्यो। नमो रथेभ्यो। रथपतिभ्यश्च वो नमः। रथपतिभ्यश्च वो नमः। रथपतिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथेभ्यो। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमः सेनाभ्यः। नमः सेनाभ्यः। नमः सेनाभ्यः। सेनानिभ्यश्च। सेनानिभ्यश्च। सेनानिभ्यश्च वो नमः। वो नमः। वो नमः। नमः सेनाभ्यः सेनानिभ्यश्च वो नमः। नमः सेनाभ्यश्च वो नमः। नमः सेनानिभ्यश्च वो नमः। திருப்பி। नमः सेनानिभ्यश्च वो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमः। सेनानिभ्यश्च वो नमः। இந்த சந்தியில வர சவுண்ட் சொல்லணும் என்ன? சேனா ஆபியஸ் சேனானிபிய. ஓகே. ஓகே. பத்மாவதி. ஹரி ஓம். நமஹ. நமஹ நமஹ. शत्रुभ्यः शत्रुभ्यः शत्रुभ्यः. संग्रहीतृभ्यश्च संग्रहीतृभ्यश्च संग्रहीतृभ्यश्च. ओ नमः. ओ नमः ओ नमः. நமஹக்கு அப்புறம் ஒரு கமா இருக்கா? இல்லையே. இருக்கா? இல்லையா? இல்ல. இல்லைன்னா போட்டுக்கோங்க, இல்லைன்னா போட்டுக்கோங்க. ஓகே, இப்ப இங்கிலீஷ்ல சொல்ற மாதிரி ஒரு கமாக்கு அப்புறம் ஒரு பாஸ். ஓகே, சோ இத சொல்லும் போது எப்படி சொல்லணும்னா நமஹ க்ஷத்ருभ्यः சங்கிரஹீத்ருभ्यश्च வோ நமஹ. So that's how it is been chanted. So ஃபாஸ்டா சொல்லும் போது அங்க பிரேக் விட மாட்டா, பட் அங்க வந்து ஒரு ஸ்மால் பாஸ் இருக்கும். ஓகே, நமஹ நமஹ நமஹ. शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः। शत्रुभ्यः सङ्ग्रहीतृभ्यश्च नमः। शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः। नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः। नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः। नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः। नमस्तक्षभ्यो नमस्तक्षभ्यो नमस्तक्षभ्यो. रथकारेभ्यश्च वो नमः। रथकारेभ्यश्च वो नमः। रथकारेभ्यश्च वो नमः। नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः। Radhika. Thank you. नमः कुलालेभ्यः। राधिका शशांक। नमः कुलालेभ्यः। नमः कुलालेभ्यः। नमः कुलालेभ्यः। कर्मारेभ्यश्च वो नमः। कर्मारेभ्यश्च वो नमः। कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः। नमः कुलालेभ्यः। नमः कुलालेभ्यः। कर्मारेभ्यश्च वो नमः। कर्मारेभ्यश्च वो नमः। कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। कुला ला மேல कुलालेभ्यः कर्मारेभ्यश्च वो नमः। कुलालेभ्यश्च कर्मारेभ्यश्च वो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः पुञ्जिष्ठेभ्यो। नमः पुञ्जिष्ठेभ्यो। नमः पुञ्जिष्ठेभ्यो। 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 निषादेभ्यश्च वो नमः। निषादेभ्यश्च वो नमः। निषादेभ्यश्च वो नमः। नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमः। नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमः। नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमः। Yes, Ramanathan. नम इषुकृद्भ्यो। नम इषुकृद्भ्यो। नम इषुकृद्भ्यो। दन्वकृद्भ्यश्च वो नमः। दन्वकृद्भ्यश्च वो नमः। दन्वकृद्भ्यश्च वो नमः। नम इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमः। नम इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमः। नम इषुकृद्भ्यो दन्वकृद्भ्यश्च वो नमः। नमो मृगयुभ्यः। नमो मृगयुभ्यः। नमो मृगयुभ्यः। श्वणिभ्यश्च वो नमः। श्वणिभ्यश्च वो नमः। श्वणिभ्यश्च वो नमः। नमो मृगयुभ्यश्वणिभ्यश्च वो नमः। नमो मृगयुभ्यश्च वणिभ्यश्च वो नमः। नमो मृगयुभ्यश्वणिभ्यश्च वो नमः। नमो मृगयुभ्यश्वणिभ्यश्च वो नमः। नमो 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 मृगयुभ्यश्च वणिभ्यश्च वो नमः। नमो मृगयुभ्यश्च वणिभ्यश्च वो नमः। नमश्वभ्यः। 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 नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यः वा नमश्वभ्यः श्वपतिभ्यश्च वा नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमश्वभ्यश्वपतिभ्यश्च वो नमः। नमः श्वभ्यश्वपदिभ्यश्च वो नमः। नमः श्वभ्यश्वपदिभ्यश्च वो नमः। Rajasekhar Subramanian. Hari Om ji. नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमः। नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमः। नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमः। नम उगणाभ्यस्तृगुंहतीभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमः। Renga, yes. नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः। Renga. Hari Om. हाँ சொல்லுங்க। नमो कृच्छेभ्यो कृच्छपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमः। नमो कृच्छेभ्यो कृच्छपदिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। विरूपेभ्यो singular intonation, double L. Okay. Ramesh Narayan Swami. नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो विरूपेभ्यो। रमेश சொல்லுங்க। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमः। नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमः। It's नमो महद्भ्यः। नमो महद्भ्यः क्षुल्लकेभ्यश्च। ओके। क्षुल्लकेभ्यश्च नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमः। नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमः। राघवन। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः। राघवन। Yes ji. नमो रथेभ्योश्च रथपतिभ्यश्च वो नमो। இல்ல ஒரு நிமிஷம்। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमो सेनाभ्यश्च वो नमो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमः। सेनाभ्यश्च वो नमः। ஜி வந்தே பாரத் போயிட்டு சரி। நமோ ரதேभ्यो நமோ। ஒரு நிமிஷம், நான் சொல்ற மாதிரி மெதுவா சொல்லு। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः। नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमः। नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमः। नमः सेनाभ्यश्च सेनाभ्यश्च वो नमो नमः शत्रुभ्यश्च संग्रणीश्च वो नमो नमः। नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यश्च संकर्तीभ्यश्च वो नमः। नमः शत्रुभ्यः संग्रहीतृभ्यश्च तेभ्यश्च वो नमो नमस्तक्षद्भ्यो रतकारेभ्यश्च वो नमः। नमः शत्रुभ्य संकरणीश्च वो नमः। नमः सत्युभ्यो रथपदिभ्यश्च वो नमः। नमः शत्रुभ्यः संकदीभ्यश्च वो नमो नमः। नमस्ते क्षोभ्यो रथकाभ्यश्च वो नमः। गणेश अय्यर। हरि ओम। नमस्तक्षद्भ्यो रतकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुञ्जुष्टेभ्यो निषादेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः। इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः। इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः। इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमः। गोविन्दराजन्। नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो। मृगयुभ्यश्वनिभ्यश्च वो नमः। नम इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो। मृगयुभ्यश्वनिभ्यश्च वो नमो नमः। स्वपतिभ्यश्च वो। ரெண்டு லைன் தான் சொல்லியிருக்கேன். नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो। मृगयुभ्यश्वनिभ्यश्च वो नमः। नम इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो। மிருகயுப்யஹ எங்க ஒரு தடவை சொல்லிருங்கோல்ல. மிருகயுப்யஸ்வனிப்யஸ்ச வோ நமஹ. மிருகயுப்யஸ்வனிப்யக்ஷ வோ நமஹ. திருப்பி சொல்லிடுறேன் நான். நம இசு கிருப்யோ தன்வ கிருப்யக்ஷ வோ நமோ நமோ மிருகயுப்யஸ்வனிப்யக்ஷ வோ நமஹ. நம இஷு கிருப்யோ தன்வ கிருப்யக்ஷ வோ நமோ நமோ மிருகயுப்யஸ்வனிப்யக்ஷ வோ நமஹ. நமோ மிருகயுப்யஸ்வனிப்யஸ்ச வோ நமோ நம யஸ்வபதிभ्यश्च வோ நமஹ. நமோ மிருகயுப்யஸ்வனிப்யக்ஷ வோ நமோ நம ஸ்வபதிப்யக்ஷ வோ நமஹ. நமோ மிருகயுப்யஸ்வனிப்யக்ஷ வோ நமோ நம ஸ்வபதிப்யக்ஷ வோ நமஹ. இன்னும் ஒரு தடவை சொல்லி கொடுத்துருங்க. நமோ மிருகயுப்யஸ்வனிப்யஸ்ச வோ நமோ நம ஸ்வபதிப்யஸ்வபதிப்யஸ்ச मृगेभ्यश्च वो नमः। नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः। नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः। ஓகே, இந்த கிளாஸோட ரெக்கார்டிங் போஸ்ட் பண்ணுவா. ஸோ முடிஞ்சா இதை ஒரு தடவை இன்னொரு தடவை ப்ராக்டிஸ் பண்ணிக்கோங்க. I don't think we will have our second class இந்த வீக் இருக்காதுன்னு நினைக்கிறேன். There is no time. நான் இன்னைக்கு ஊருக்கு போகிறேன். நாளைக்கு காத்தால எடுக்க முடியாது. நாளைக்கு காத்தால தான் போய் ரீச் ஆகும். பாசிபிள். சண்டே கிளாஸ் இருக்கு, எனக்கு கிளாஸ் இருக்கு. So next Monday we will meet again. அப்போ we will சேர்த்து we will do it. சரியா? ஓகே, சரி சார். சரி, கேளுங்க, நிறைய ப்ராக்டிஸ் பண்ணுங்க. இந்த இதுல நிறைய இந்த அனுவாதத்துல ட்விஸ்ட் நிறைய இருக்கு குருஜி. கண்டிப்பா அது இன்னும் நெக்ஸ்ட் ஒரு பேராக இருக்கும், இந்த ஒரு பேரா இருக்கும், அதுக்கப்புறம் கொஞ்சம் சிம்பிள் ஆயிடும். நோ பவாய்ச்சல் சிம்பிள் ஆயிடும். ஓகே, பிராக்டிஸ் பண்ண வந்துரும். இல்ல கொஞ்சம் சொல்றாங்க ருத்ரம்னா சும்மா இல்லையே, கஷ்டம் இல்லையே, கஷ்டமே, கொஞ்சம் கஷ்டப்படணும்ல, மெனக்கடணும். இல்ல கொஞ்சம் நிறைய பேர் ஃபாஸ்டா சொல்றாங்க. நானும் சொல்றேன் ஸ்லோவா சொல்லி, பட் எல்லாரும் ஆல்ரெடி பிராக்டிஸ் ஆயிட்டாங்க நல்லா, ஸோ அதனால ஃபாஸ்டா சொல்றாங்க. நான் என்ன பண்றேன், நான் ஸ்லோவா சொல்றேன், பட் அவ ஃபாஸ்டா சொல்றா, அதனால ஒன்றும் பண்ண முடியாது. அது கொஞ்சம் ஃபாலோ பண்ண கொஞ்சம் கஷ்டமா இருக்குது. கொஞ்சம் ஸ்லோவாவே சொல்லலாம், புரியுறது. பட் யா, ஏன்னா யாரு ரிப்பீட் பண்றாலோ எல்லாரும் ஒன் திங் மைண்ட்ல வச்சுக்கணும். நீங்க உங்களுக்கு மட்டும் ரிப்பீட் பண்ணல, பட் கூட இருக்கிறவா கூட உங்க கூட இருக்கிற எல்லாருக்குமே சேர்த்து நீங்க ரிப்பீட் பண்றீங்க. அதனால பெஸ்ட் அது நான் சொல்றேன், நீங்க ஃபாஸ்டா போவேன், என்னை விட ஃபாஸ்டா கூட சொல்லுவேன். ப்ராக்டிஸ் பண்ண வந்துடும். ப்ராக்டிஸ் இப்போ பண்ணும்போது ஃபர்ஸ்ட் டைம் சொல்லும் போது தயவு செய்து மெதுவா சொல்றோம், ஸோ that இந்த இன்டோனேஷன்ஸ் எல்லாமே கரெக்டா இருக்கும். ஏன்னா நீங்க மாத்தி கத்துட்டேன்னா திருப்பி கத்துக்கிறதுங்கிறது வந்து ரொம்ப கஷ்டம். இங்க யாராவது இருந்தாலும் கேட்டு பாருங்க, ஆல்ரெடி நான் கத்துட்டேன், அதை அன்லேர்ன் பண்ணி ரீலேர்ன் பண்ணுங்கிறது வந்து ரொம்ப கஷ்டம். அதனால கத்துக்கும் போது கரெக்டா கத்துக்கணும். சரியா? பக்தி உங்களுக்கு. ஓகே. ஓம் சாந்தி சாந்தி சாந்தி. யதக்ஷர பதப்ரஷ்டம் மாத்ராஹீனம் து யத்பவேத் தத்சர்வம் க்ஷம்யதாம் தேவ நாராயண நமோஸ்துதே. விசர்கபிந்து மாத்ராணி பதபாதாக்ஷராணி ச न्यूनानि चातिरिक्तानि समक्ष्व पुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। हरि ओम तत्सत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवाद गुरुजी। ओके धन्यवाद। हरि ओम। Thank you. Hari Om Guruji. Hari Om. Hari Om. Hari Om. Hari Om. Next class will be on Monday and Tuesday, na Guruji? Ama, Monday, Tuesday. Hari Om. Hari Om.